अभिवादये अहमस्मै नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। छात्रत्रयस्य मृत्योः अनन्तरं साम्प्रतं जागरूकः दिल्लीनगरनिगमः। भूगततले प्रवर्तमानानि 13 प्रतियोगिपरीक्षाप्रशिक्षणकेन्द्राणि चिह्नीकृतानि। आक्रोशान्विताः छात्राः कुर्वन्ति तावत् दिल्ली प्रशासनं विरुध्य प्रदर्शनम्। अद्य भाजपेति दलं केजरीवाल प्रशासनम् एतद्विषये परिपृच्छेत्। संसदि अद्यापि वित्तसंकल्पपत्रे प्रवर्तेत चर्चा। दिल्ल्याः प्रतियोगिपरीक्षा प्रशिक्षणकेन्द्र दुर्घटना विषयः अपि तत्र भवेत् उपस्थापितः इति अनुमानम्। मद्यगतनीति प्रवञ्चना प्रकरणे आरोपिणः अरविन्द केजरीवालस्य मुक्तियाचनायाम् उच्चन्यायालयः अद्य श्रावयेत् निर्णयम्। मनीष सिसोदिया इत्यस्य मुक्तियाचनायाम् अपि शीर्षन्यायालये तावत् वादश्रवणम्। लखनऊ इत्यत्र अद्य भाजपा इत्येतस्य दलस्य पश्चवर्तिवर्गीयाणां प्रदेशकार्यसमितेः प्रमुखोपवेशनम्। मुख्यमन्त्रिणं योगिनं समेत्य द्वौ अपि उपमुख्यमन्त्रिणौ भवेतां सम्मिलितौ। दशासनेषु विधानसभायाः उपनिर्वाचने पश्चवर्तिवर्गीयान् स्वीकृत्य जयनीतिनिर्माणाय भवेत् चर्चा। अभिनव राष्ट्रियशिक्षानीतेः प्रवर्तनात् परं चतुर्वर्षपूर्त्यवसरः अद्य। दिल्ल्याम् अखिल भारतीय शिक्षा समागमस्य आयोजनं तावत् अद्य। शिक्षामन्त्री धर्मेन्द्र प्रधानः कुर्यात् अनेक पदक्रमाणां समारम्भम्। टोक्यो नगरे अद्य क्वाड इत्येतेषां देशानां विदेशमन्त्रिणां समुपवेशनस्य भवेत् समायोजनम्। विदेशमन्त्री डॉ एस जयशंकरः हिंद प्रशांत क्षेत्रे क्वाड इत्येतस्य समूहविशेषस्य अधुना यावत् जातान् प्रयासान् समाश्रित्य कुर्यात् समीक्षणम्। अथ भविष्यगतसहयोगविषयेषु अपि विदध्यात् वार्ताम्। अथ पेरिस् ओलम्पिक् इत्येतस्यां प्रथितप्रतियोगितायाम् अद्य भारतं 10 मीटर्स् एयर राइफल शूटिंग इत्यत्र पदकद्वयं जेतुम् आशान्वितम्। रमितार्जुनयोः भवेत् समेषां भारतीयानां दृष्टिः। पुरुष हॉकी दलं भारतीयं तावत् अर्जेंटीना दलविरुद्धं क्रीडेत्। साम्प्रतं वार्ताः विस्तृतीकृताः। मनु भाकर इत्यसौ पेरिस् ओलम्पिक् इत्येतस्यां हि प्रतियोगितायां देशाय प्रथमं पदकं प्राप्य देशस्य स्वस्य च सम्माननं संवर्धितवती। मनु भाकरः एतस्यां हि ओलम्पिक् प्रतियोगितायां कांस्यपदकं समर्जितुं सफला संवृत्ता। एवं हि असौ 12 वर्षेभ्यः पश्चात् ओलम्पिक् प्रतियोगितेतिहासे लक्ष्यवेधवर्गे पदकं प्राप्तवती। मनुः ओलम्पिक् प्रतियोगितेतिहासे तावत् असौ प्रथमा भारतीया महिला क्रीडिका जाता या अत्र पदकं प्राप्तवती। 10 मीटर्स् एयर पिस्टल इत्यत्र वस्तुतः मनु भाकर इत्येतया स्पर्धारम्भात् प्रभृति एव शीर्षत्रये स्वकं स्थानं स्थिरीकृतमासीत्। अन्ततः च असौ तृतीयं स्थानम् अवाप्य कांस्यपदकं प्राप्तुं सफला जाता। एतस्याः स्पर्धायाः स्वर्ण-रजतपदके दक्षिणकोरियादेशस्य लक्ष्यवेध क्रीडिकाभ्यां प्राप्ते इत्यपि अवधातव्यम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः मनु भाकर इत्येतस्याः ओलम्पिक् प्रतियोगितायां स्वस्पर्धावर्गीयां कांस्यपदकरूपां सफलताम् अभिलक्ष्य अभिनन्दनं कृतवती। सामाजिकान्तर्जालपटले एक्स इत्यत्र असौ सन्दिष्टवती यत् 10 मीटर्स् एयर पिस्टल इत्येतस्यां लक्ष्यवेधस्पर्धायां कांस्यपदकप्राप्त्या सह पेरिस् ओलम्पिक् इत्यत्र भारतस्य पदकसङ्ख्या समारम्भणाय मनु भाकर इत्येतस्यै वर्धापनानि। असौ लक्ष्यवेधस्पर्धायाम् ओलम्पिक् प्रतियोगितापरं पदकं प्राप्तवती प्रथमा भारतीया क्रीडिका अस्ति। भारतं मनु भाकर इत्येतस्यां गर्वभावम् अनुभूयमानमस्ति। तस्याः गौरवविवर्धकः प्रक्रमः क्रीडकेभ्यः विशेषतः महिलाभ्यः किं वा क्रीडिकाभ्यः प्रेरणाप्रदायकः अस्ति। अहं कामये यद् असौ भविष्ये उपलब्धीनाम् अधिकाधिकशीर्षस्तरान् संस्पृशेत् इति।
प्रधानमंत्री नरेंद्र मोदी अपि मनु भाकर इत्येतां पेरिस् ओलम्पिक् इत्यत्र कांस्यपदकस्य समवाप्त्यै अभिनन्दनं कृतवान्। प्रधानमंत्री तत्र एक्स इत्याख्ये सामाजिकान्तर्जालपटले मनु भाकर इत्येतां साभिनन्दनं वर्धापयन् लिखितवान् यत् ऐतिहासिकं पदकम् एतत् पेरिस् ओलम्पिक् इत्यत्र भारतस्य प्रथमं कांस्यपदकं जेतुं वर्धापनमस्तु मनु भाकर। एषा सफलता एतदर्थम् अधिकविशिष्टा यतः असौ भारतार्थं लक्ष्यवेधस्पर्धायां पदकं प्राप्तवती प्रथमा महिला अस्ति संवृत्ता। एषा नूनम् अविश्वसनीया समुपलब्धिः अस्ति। प्रधानमंत्री मोदी तावत् ततः परं मनु भाकर इत्येतया सह दूरभाषद्वारा अपि सवर्धापनं संवादं साधितवान्। नमस्ते केन्द्रीय मंत्री मनोहर लाल खट्टरः गतदिने राजस्थानस्य जयपुरे पत्रकारवार्ता सत्रं समबोधयत्। तत्र असौ उक्तवान् यत् यदा देशस्य अर्थव्यवस्था $5 ट्रिलियन मिता भविष्यति तदा राजस्थानराज्यं $50+ बिलियन मितराशेः लक्ष्यं स्वीकृत्य अग्रेसरं भविष्यति। असौ उक्तवान् यत् राजस्थानं विकासं रिक्थं च युगपत् स्वीकृत्य एव अग्रे गच्छेत्। दिल्लीस्थे प्रथिते प्रतियोगी परीक्षा प्रशिक्षण केन्द्रे जातायां दुर्घटनायां त्रयाणां छात्राणां दुःखद मृत्युप्रकरणस्य कारणं तत्र जातः जलप्लवः इति उच्यते। ध्यानास्पदमस्ति यत् मुखर्जीनगरस्य क्षेत्रे एतस्मिन् गतदिनानि यावत् जलौघस्य समस्या आसीत्, परन्तु दिल्ली प्रशासनेन एतदालक्ष्य न किमपि संज्ञानं गृहीतमिति। तावदेतत् अभिलक्ष्य संघलोकसेवायोगस्य परीक्षार्थं सन्नद्धतासंलग्नाः छात्राः घोरविरोधप्रदर्शनं विहितवन्तः। रुष्टाः छात्राः प्रतियोगी परीक्षा प्रशिक्षण केन्द्रस्य सञ्चालकं दिल्ली नगर निगमं दिल्ली प्रशासनं च एतत् स्थूलप्रमादस्य प्रत्यक्षकारणत्वेन प्रतिपादितवन्तः। भाजपा इत्येतत् दलीयः प्रवक्ता शहजाद पूनावाला इत्यसौ दिल्लीस्थे प्रशिक्षणकेन्द्रे जातां दुर्घटनां निधाय आम आदमी पार्टी इति दलं प्रबलतया आक्षिप्तवान्। असौ न्यरूपयत् यत् दिल्ली प्रशासनस्य प्रमादात् भ्रष्टाचारात् च एतादृश्यः दुर्घटनाः वारं वारं भवन्ति इति। समाजवादी पार्टी इत्येतस्य दलस्य विधायकः माता प्रसाद पाण्डेय इत्यसौ उत्तरप्रदेश विधानसभायां प्रतिपक्षनेतृत्वं निभालयेत्। ध्यानास्पदमस्ति यत् अखिलेश यादवः पूर्वं विधायकदलस्य नेता आसीत्, किन्तु संसदि स्वनिर्वाचनात् परम् असौ विधानसभातः त्यागपत्रं प्रदत्तवान्। राजस्थान स्थितस्य जगद्गुरुरामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य षष्ठः दीक्षान्तसमारोहः अनतिचिरं सम्पन्नतां गतः। राज्यपालः कलराजमिश्रः तत्र मुख्यातिथिरूपेण समुपस्थितः आसीत्। असौ स्वीयसम्बोधने परामृष्टवान् यत् विश्वविद्यालयः प्राचीननव्यज्ञानपरम्परयोः समन्वयं कुर्वन् संस्कृतसंस्कृत्योः प्रसारं कुर्यात्। संस्कृतमाध्यमेन भारतम् आत्मनिर्भरं कर्तुं शक्नुमः, एतदर्थम् अस्माभिः सर्वैः सम्मिल्य कार्यं करणीयम् इत्यपि असौ निवेदितवान्। समारोहे चित्रकूटतः आगताः स्वामी रामभद्राचार्याः तत्र उपस्थितान् समबोधयन्। विश्वविद्यालयस्य कुलपतिः च प्रोफेसर रामसेवक दुबेः विश्वविद्यालयस्य प्रगतिप्रतिवेदनं प्रस्तुतवान्। समारोहे नवदिल्ली स्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतये प्रोफेसर श्रीनिवास वरखेडिवर्याय स्वामिभ्यः रामभद्राचार्येभ्यः च डिलिट् इति मानदोपाधिः प्रदत्तं गतः। दीक्षान्तसमारोहे राज्यपालः कलराजमिश्रः 12 स्वर्णपदकानि 27 विद्यावाचस्पत्युपाधीन् च छात्रछात्राभ्यः प्रदत्तवान्। सञ्चालनं तावत् शास्त्री कौशलेन्द्रदासः, धन्यवादज्ञापनं च कुलसचिवः प्रियव्रतसिंहः अकुरुताम्। भारत-श्रीलङ्का क्रिकेट् दलयोः मध्ये 20-20 क्रिकेट् क्रीडा प्रारूपस्य स्पर्धात्रयसमन्वितायाः श्रृङ्खलायाः द्वितीया स्पर्धा ह्यः पल्लिकेले नगरे जाता।
यत्र प्रथमं क्रीडता श्रीलङ्कादलेन 61 धावनाङ्काः अर्जिताः। तावत् लक्ष्यानुसरणक्रमे भारतीयप्रक्रमः एव वृष्ट्या बाधितः जातः। ततः डकवर्थ लुईस् स्टर्न इत्याख्यविधिमाध्यमेन भारताय विजयलक्ष्यम् 8 कन्दुकक्षेपचक्रेषु 78 धावनाङ्काः एवं निर्धारिताः जाताः। भारतीयदलेन तावत् यशस्वी सूर्यकुमार हार्दिक इत्येतेषां तीव्रतरवेल्लनप्रदर्शनबलात् सप्तमेव कन्दुकक्षेपचक्रे 81 धावनाङ्कसमर्जनपुरस्सरं विजयः अधिगतः। ज्ञातव्यतथ्यमेतत् यत् नूतनप्रशिक्षकस्य गौतमगम्भीरस्य अथ च 20-20 क्रिकेट् क्रीडाप्रारूपे नूतनस्य नायकस्य सूर्यकुमारयादवस्य नेतृत्वे क्रीडितायां प्रथमस्पर्धायामपि भारतीयदलेन श्रीलङ्कादलं 43 धावनाङ्कैः प्रभाविरीत्या पराजितमासीत्। ध्यातव्यम् एतदपि यत् परह्यः प्रभृति आगस्ट् मासस्य 7 दिनाङ्कं यावत् जायमाने क्रिकेट् क्रीडाक्रमे देशद्वयमध्ये स्पर्धात्रयान्विते 20-20 एकदिवसीय शृङ्खले क्रीड्यमाने, यत्र 20-20 शृङ्खलायाः तृतीया स्पर्धा साम्प्रतम् अवशिष्टा, या श्वः अर्थात् मङ्गलवासरे पल्लिकेले इत्यत्रैव क्रीड्येत। तावत् भारतेन 20-20 शृङ्खलायां स्पर्धाद्वयं विजित्य अजेयत्वमस्ति आसादितम्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।